Ganpati Bappa Moriya! Ganpati Bappa Moriya! Ganpati Bappa Moriya! Moriya Re Bappa Moriya! Yeah.
Jai Ganesh, Jai Ganesh, Deva. Jai Ganesh.
साधके शरणे त्र्यंबके गौरे नारायणे नमोस्तुते ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पते दधातु। ॐ या देवी सर्वभूतेषु दिव्यरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनोहरे सर्वमङ्गलमङ्गले शेषवासाधके शरणे त्र्यंबके गौरे नारायणी नमोऽस्तुते नारायणी नमोऽस्तुते नारायणी नमोऽस्तुते। ये भूता विघ्नकर्तारेस्ते न जन्तु शिवागया अपक्रमन्तु भूतानि पिशाचा सर्वतो दिशं सर्वेषां विरोधेन पूजा कर्म समारम्भे यदत्र संस्थितं भूतं स्थानमासीत् सर्वतः स्थानं त्यक्त्वा तु तत्सर्वयत् यत्रस्थं तत्र गच्छन्तु भूतपेत्र पिशाचाद्या अपक्रमन्तु राक्षसा स्थानदस्मात् व्रजनत्व स्वीकरोमि भुवद्विमां भूतानि राक्षसा वापि यत्र तिष्ठति केनन तेषामप्यन्तु गच्छन्तु पूजा कर्म करोम्यहम्। अवे चोखा जमनात्मा लई लेवानो अने चार दिशामां वधाव। ॐ पूर्वे इन्द्राय नमः दक्षिणे यमाय नमः पश्चिमे वरुणाय नमः उत्तरे कुबेराय नमः उद्वे ब्रह्मणे नमः तदधंसभीमाय नमः। ॐ ह्रीं पृथ्वीतया दुता लोका देवी त्वं विष्णुना दुता त्वं च धारयमा देवी पवित्रं कुरु सर्वदा भूमि पर जमीन पर। ॐ भूमे नमः सकल पूजार्थे गंधात्मक पुष्पाणि समर्पयामि ॐ भूमे नमः सकल पूजार्थे प्रार्थना पूर्वक नमस्कारान् समर्पयामि। वे हाथ जोड़ी ने भगवान ने नमस्कार करी अपाला। ॐ ह्रीं श्रीमन् महागणाधिपते नमो नमः विष्णु देवताभ्यो नमो नमः गुरु देवताभ्यो नमो नमः ग्राम देवताभ्यो नमो नमः साल देवताभ्यो नमो नमः वाणी हिरण्य गर्भाभ्यां नमः ह्रीं लक्ष्मीनारायणाभ्यां नमो नमः उमामहेश्वराभ्यां नमो नमः सच्ची पुरंदराभ्यां नमः ह्रीं मातृपितृ चरण कमलेभ्यो नमो नमः सर्वेभ्यो देवेभ्यो नमो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः पुण्यं पुण्याधिगमायोः। ॐ ह्रीं शुमुखस्य कदन्तस्य कपिलो गजकर्णक लम्बोदरस्य विकट विघ्ननाश विनायक धूम्रकेतु गणाधक्ष बालचंद्र गजानन द्वादशैतानि नामानि यपठेत् सुनयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य जायते शुक्लाभराधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं जाये सर्वविघ्नोपशान्तये अभीप्सिता सिद्धार्थ पूजितो यशुरासुर सर्वविघ्नहरस्तस्मै गणाधिपते नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरणे त्र्यंबके गौरी नारायणी नमोऽस्तुते सर्वदा सर्वकारेषु नास्ति तेषामङ्गलं येषां हृदयस्थो भगवान् मङ्गलाय तनोहरे तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते ते त्रिगुह्यं स्मरामि लाभस्ते सां जयस्ते सां कुतस्ते सां पराजय येषामिन्दि वरिष्यामो हृदयस्थो धनार्दनः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूति दूरवाणि देवतिर्ममः। सर्वेष्वाब्धकारेषु त्रयस्य भुवनेश्वरा देवादिसन्तु नश्चिद्धिं ब्रह्मेशान् जनार्दनः विनायकं गुरो भानि ब्रह्म विष्णु महेश्वरान् सरस्वती प्रज्ञादो सर्वकार्याणि साधयेत्। ॐ ह्रीं सिद्धिबुद्धिसहित महागणाधिपते नमः सकल पूजार्थे प्रार्थना पूर्वक नमस्कारान् समर्पयामि नमस्करोमि। ॐ ह्रीं मकर
शंकरस्तं पासहस्तं मुमुक्षां पतिमीश्वरं आह्वये प्रतिशिष्यं वरुणं व्यालसा प्रतिमं मम हिं प्रतिष्ठा सर्वदेवानां मित्रा वरुणनिर्मिता प्रतिष्ठा ते करोम्यत्र मण्डले देवते च ॐ ह्रीं शंकरस्य वरुणसाङ्गा सपरिवार सहस्य शक्तिं आह्वयामि स्थापयामि शुभसिद्धिवरदो भवः। ॐ ह्रीं वरुणाय नमः ह्रीं वरुणाय नमः ह्रीं वरुणाय नमः ह्रीं वरुणाय नमः। ॐ ह्रीं कलशस्य मुखे विष्णु कंठे रुद्र समासिता मूले तत्र सितो ब्रह्मा मध्ये मातृगणाधिपा कुक्षोतु सागराशैला सप्तदीपा वसुन्धरा ऋग्वेदो यजुर्वेदो सामवेद विथवर्ण अङ्गेश्व संहिता सर्वे कलशा सुसमासितात्र गायत्री सावित्री शान्तिपुष्टिहरी तदा गायन्तु मम शान्तर्तत्कृत्सत्सहकारकाङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेष्वं सन्निधिं कुरु ब्रह्मोदरतीर्थानि कलेष्वञ्चिन्तयामि तेन शक्तेन मे देव तिरुपते दिवाकर। ॐ पूर्वे ऋग्वेदाय नमः दक्षिणे यजुर्वेदाय नमः पश्चिमे सामवेदाय नमः उत्तरे अथर्ववेदाय नमः। अपापान्तये मध्ये ॐ वरुणाय नमः। बिहार मंदिर कड़श प्रार्थना करी आत्माने जहाँ मेरे चौकी पड़े जैसे ले आओगे। ॐ ह्रीं देवता देवदानं संवादे मध्यमाने महोदधो उत्पन्नोऽसि तदा कुम्भो विद्रुतो स्वयं त्वयि सर्वतीर्थानि देवाः सर्वे त्वयि स्थिता त्वयि तिष्ठन्ति भूतानि त्वयि प्राणा प्रतिष्ठिता शिवम् स्वयं त्वमेवासि विष्णु त्वं प्रजापति आदित्या वसवो रुद्रा विश्वदेव सपेतुका त्वप्रसादामि पूजाम कर्तुमि हेदरोदभव सान्निध्यं कुरु मे देव प्रसन्नो भव सर्वदा। ॐ ह्रीं वरुणाय नमः ह्रीं वरुणाय नमः वरुणं आह्वयामि स्थापयामि। ॐ ह्रीं वरुणाय नमः ॐ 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 वरुणाय नमः। सकल पूजार्थे गंधात्रक पुष्पाणि समर्पयामि।
Thank you.
विष्णु विष्णु श्रीमद भगवत महापुरुष सूर्य महाशय काल चक्र अत्यत्यादि मासा माते शुभ मास शुभ पक्ष शुभ तिथो शुभ वार शुभ नक्षत्र बोलो मम समस्त पाप क्षय पूर्वक संपूर्ण सुख प्राप्ति अर्थम धन धान्य लक्ष्मी वृद्धि अर्थम पुत्र पौत्रादिक सुख प्राप्ति अर्थम आरोग्य आयुष्य ऐश्वर्य प्राप्ति अर्थम सकल मनोरथ कार्य सिद्धि अर्थे सर्व उपद्रव शांति पूर्वक सर्व प्रकारेण सुख प्राप्ति अर्थम अहम गणपति स्थापनम पूजनम करीशे બે હાથ જોડી અને શાંતિ પાઠ કરવાનો ઓમ યા શ્રી સ્વયં સુકૃતિના ભવેનેશ્વલક્ષ્મી પાપાત્મના કૃત ધિયાં હૃદયેષુ બુદ્ધે શ્રદ્ધા સતાં કુલજન પ્રભવસ્ય લજ્જા તાં ત્વં નતા સ્મ પરિપાલય દેવી વિશ્વમ કિં પરણયાં તવ રૂપમ મચયંત સુરક્ષયકારી ભૂરી કિં ચાહવે સુચરિતાનિ તવાતિયાનિ સર્વેષુ દેવ સુરદેવ ગણાદિકેષુ હેતુ સમસ્ત જગતાં ત્રિગુણાપિ દોષે નર્ગ્યાયસે હરિહરાદિ વિરભ્ય વ્યારા સર્વાશ્રયાખિલમિદં જગદસ્ય ભૂતમ અવ્યાકૃતા હિ પરમા પ્રકૃતિ સર્વજ્ઞા યશ્ચા સમસ્ત સુરતા સમુદીરણેન તૃપ્તિ પ્રયાતિ સકલેષુ મકેષુ દેવી સ્વાહા શિવૈ પિતૃગણશ્ચ ચ તૃપ્તિ હેતુ રુદ્રાશયે ત્વમય એવ જનેષ્વ દચ્ચ ઓમ શાંતિ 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 જય ગણેશ જય ગણેશ ચાર પૂજા તારી દંત દયા ચાર પૂજા તારી પરિત સાર મૂર્તિ મૂર્તિ સવારી કામ ચડે ફૂલ ચડે ઓર ચડે ફૂલ ચડે ઓર ચડે Thank you.
देवा जय गणेश देवा जय गणेश देवा प्रदक्षिणां पदे पदे श्री गजानन गणपति महाराज गणपति बाप्पा ¿Cómo te llamas?